नीराजनानन्तरे अर्घ्यं समर्पयामि योपां पुष्पं वेद पुष्पवान् प्रजावा अपामायतनम् आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति असौ वै तपन्नान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति योक्तुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठति देवीं वाचमजनयन्त देवाः तां विश्वरूपाः पशवो वदन्ति सा नो मुन्द्रेशमूर्धं दुहाना उपसुष्टुतैतो राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महादेवाय नमः श्रीरङ्गमल्लिकार्जुनाय नमः माताकमलाम्बिकायै नमः वेदोक्तमन्त्रपुष्पान् समर्पयामि ओम प्रकृष्टपापनाशाय प्रकृष्टफलसिद्धये प्रदक्षिणं करोमि सुप्रसीद परमेश्वर नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यपतये अंबिकापतये उमापतये पशुपतये नमो नमः जङ्गमसमल्लिकार्जुनाय नमः वरदराम्बिकायै नमः प्रदक्षिण नमस्कारान् करोमि ओम तन्महेशाय विद्महे वाक्विशुद्धाय धीमहि तन्नः शिवः प्रचोदयात् ओम हरिं कदाम्बिकायै विद्महे महाकपायै धीमहि तन्नो गौरी प्रचोदयात् श्री भ्रमराम्बिका समेत जङ्गममल्लिकार्जुनाय नमः प्रसन्नाद्यं समर्पयामि नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टमहोत्तराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्कर पार्वतीभ्यां जङ्गममल्लिकार्जुनाय नमः स्तोत्रं श्रावयामि यस्य स्मृत्या च नामोक्ता तपः पूजक्रियादिषु न्यूनं सम्पूर्णकाव्याति सद्या वन्दे सदाशिवं मन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वर यत्पूजितं मया देव परिपूर्णं तदस्तुते कनया शरन्नवरात्रमहोत्सव दशमदिनस्य पूजया श्री भ्रमराम्बिका समेत जङ्गममल्लिकार्जुनस्वामी देवता सुप्रीतौ सुप्रसन्नौ वरदो भवतु साक्षादिरण्योदकं विसृज्याम् अथ उत्तरनीराजनं कल्पयामि ॐ नमस्ते भ्रमराम्बिका समेत क्षेत्रनाथ जंगम मल्लिकार्जुन स्वामी देवता महाराज की सर्वे भवन्तु सुखिनः सर्वे सन्तु दयावराः सर्वे भद्रदिनः ಏನು ಈ ನಕ್ಷತ್ರ ಸಂಬಂಧಿಸಿದಂಗೆ ನವರಾತ್ರಿ ವಿಷಯಗಳು ಸಹ ನೆರವೇರಿಸಲಿ 11 ದಿವಸ ನವರಾತ್ರಿಯಿಂದ 9 ದಿವಸ ಬಂದು ವಿಜಯದಶಮಿ 10 ದಿವಸ 10 ದಿವಸಕ್ಕೆ ಮುಗಿಯೋದು ಬಾ ಕಲ್ಪಲ್ಲ ಪ್ಲೇಟ್ ಸೈಡ್ ಹಾಂ कोई मिच बात है ಫೋಟೋಲು ವೇಯದ್ದು अब ತಿನ್ಬಿಟ್ಟು ಬನ್ನಿ ವೈಟು ಬಂದಿರಿ ಹಾಕೊಂಡ್ರೆ ತಿಂದ್ರೆ ತಿನ್ಕೊಂಡು ಬನ್ನಿ ఈ బొద్దు జంగమ మల్లికార్జున బ్రహ్మరాంబదేవి గుడిలో దసరా పూజ చాలా బ్రహ్మాండంగా అయింది పూజలు. ఈ బొద్దు పళని
హిందూపూర్ పళని వాళ్ళది పూజ, హిందూపూర్ పళని వాళ్ళది పూజ. మళ్ళా అన్నదానము కట్టడ కుழுவோలు தொடர்ந்து 10 நாளுக்கு இத்தா உண்டாரு. கட்டட குழுவோல் விஜயகுமார், ஏஜிஆர், మురుగేష్ అందరూ ఇస్తా ఉన్నారు. నా పేరు రవి గుడి పేరు నా పేరు ఎప్పుడైనా వద్దు.